भ्रान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः ओमिन्द्राय नमः विश्वधत्रे भूतानां सत्ये देवी भूतसततं तस्य देवीत्वं नमो नमः चिरन्तरूपे जात्यन्त चिरन्तजगतं नमस्तस्यै नमो नमः भूतसुरस्य पुरवङ्गभ्रष्ट स्वस्ये सुरनाथ दिनेश्व सुवितां देवी पुरन्ते देवी शुभानन्दं सरस्वती ओम शुभाजने भद्राणि वहन्ते पुरापुरी वरदां देवी सा प्रदान्तं चतुराङ्गभूतं प्रत्येके स्वरणाभूतं सुरसोमानतं सत्ते देवी हन्ते सर्वप्रधानं भक्तिविनाशनभिन्नचित्तेन एतावत्समयमगदिवं तत्समर्थं सामनं योजितं देवी सन्नरं नीलप्राणं सर्वविहन्ते भक्तं दुलाभं पश्येते समत्कारावत्यादेशं सर्वपापं सर्वमतं सर्वसिद्धानि शुद्धं महादेवं सत्सन्ते देवी नमस्तेतं समरं येषं धेन पराजितं वसीसादत्तं सत्ते पर्वतं भक्तिकारितं नमस्कातं लोभेदश्रीस्तस्तं दिनेशक्षेतुरार्पणं भक्ते भावं सर्वतेन कालिकौस्ते समागतं